जब जुड़े लोग से लोग, वोट से वोट बने, तब लोकतंत्र का सिस्टम। एतत् विश्वस्य बृहत्तम लोकतन्त्रस्य अस्ति निर्वाचनम्। अस्मिन् समये अस्माभिः प्रबलतया कर्तव्यमस्ति मतदानम्। न कश्चित् बहिर्त्यक्तव्यः, न च एषः समूहः भवेत् विच्युतः। सर्वे मतदानं करिष्यन्ति यथा पूर्वं नाभवत् कदापि। अथ सर्वे वदन्तु निर्वाचनोत्सवः देशस्य गौरवम्। निर्वाचनोत्सवः देशस्य गौरवम्। लोकतंत्र में वोट डालना हम वोटरों का कर्तव्य और जिम्मेदारी बनती है। जितना ज़्यादा मतदान होगा, हमारा लोकतंत्र भी उतना ही ज़्यादा मजबूत होगा। अपने वोट की शक्ति का एहसास है हमें वोट करने जाना है। लोकतंत्र के महापर्व में हमें अपना फर्ज निभाना है। नमस्कारः श्रोतारः, मतदाता जंक्शन इत्यस्मिन् कार्यक्रमे भवतां स्वागतम्। अधुना एव भवन्तः बिहार राज्यस्य प्रसिद्ध गायिकायाः मैथिल्याः वाणीं श्रुतवन्तः। मित्राणि, अद्य वयं राजनैतिकदलानां विषये चर्चां करिष्यामः। वयं सर्वे जानीमः यत् निर्वाचनेषु राजनैतिकदलानां भूमिका महत्त्वपूर्णा वर्तते। यतोहि अस्माकं देशे निर्वाचनं कर्तुं भारतस्य निर्वाचनायोगस्य दायित्वमस्ति। अतः आयोगः मतदातॄणां सर्वासां सुविधानां पूर्णतया ध्यानं ददाति, अपि च सर्वेषां राजनैतिकदलानां सर्वान् आवश्यकतान् अपि पूर्णरूपेण पालयति। तेषां कृते निर्वाचनप्रतिस्पर्धायाः प्रक्रियामपि सुलभा करोति। हम मिलकर करेंगे सरकार का निर्माण, चलो हो जाओ तैयार, चुनो अच्छी सरकार। मित्राणि, देशे लोकसभा निर्वाचनानि प्रचलन्ति, तथा च लोकतन्त्रस्य अस्मिन् उत्सवे निर्वाचनेषु भागं ग्रहीतुम् इच्छतां जनप्रतिनिधीनां राजनैतिकदलानां च समानावसरं प्रदातुं निर्वाचनायोगः प्रयतते। प्रार्थीनाम् आवेदनार्थम् अपि च नामाङ्कनार्थम् IT एप्लिकेशन्स् एण्ड् पोर्टल्स् इति निर्मितः अस्ति, येन सर्वे निर्वाचनप्रक्रियायां सहजतया सम्बद्धः भवितुमर्हन्ति। एवं च निर्वाचनप्रक्रियायाः नियमानुसरणं कर्तुं शक्नुवन्ति। मित्राणि, अभ्यर्थिनः राजनैतिकदलानि च निर्वाचनायोगस्य जालपुटं www.eci.gov.in इत्यत्र गत्वा राजनैतिकदलस्य विभागे नोदनं कर्तुं शक्नुवन्ति, यत्र राजनैतिकदलम् अभ्यर्थी च इति द्वौ खण्डौ स्तः। अस्मिन् पृष्ठे भवन्तः अन्तर्जालशपथपत्रस्य प्रस्तुतेः आरभ्य राजनीतिकदलानां पञ्जीकरणस्य दिशानिर्देशमपि द्रष्टुं शक्नुवन्ति। आम्, अवश्यं। तथा च राजनैतिकदलानां परस्परसौहार्दस्य विषये, निर्विवाद निर्वाचनस्य विषये च चर्चां कुर्वन्तः भारतस्य मुख्यनिर्वाचनायुक्तः राजीवकुमार महोदयः अद्यैव किम् उक्तवान् इति शृणुमः। My appeal to the political parties again. We are very committed for ethical political discourse. I would like parties to again appeal that please maintain decorum in campaigning and refrain from abuses and personal attacks. राजनीतिक दलों को बहुत पर्सनल अटैक से बचना चाहिए। फिर मुझे बदर साहब का एक शेर याद आता है, दुश्मनी जमकर करो लेकिन ये गुंजाइश रहे। दुश्मनी जम के करो लेकिन ये गुंजाइश रहे, जब कभी हम दोस्त हो जाएं तो शर्मिंदा ना हो। अस्तु मित्राणि, अधुना कस्यचित् राजनैतिकदलस्य सदस्याः कथं तेषां प्रस्तुति कुर्वन्तः सन्ति कोलाहलेन तत् शृणुमः। तत्र घटना कीदृशी वर्तते तदपि शृणुमः। अभिनन्दनं भ्राता, अभिनन्दनं भ्राता। आम् त्वमपि ग्रहण भ्राता। अरे शर्करा रहितमस्ति लड्डुकं, त्वमपि खादतु। लड्डुकं खादतु भ्रातः, एषः अतीव स्वादिष्टः। अस्तु एवम्। आम् शम्भु, किं वक्तुमिच्छसि वदतु। प्रेम भ्राता, कृपया एकं वचनं तु शृणोतु। आम् शम्भु, किं वक्तुमिच्छसि वदतु। वयं किमपि अवगन्तुम् असमर्थाः भ्रातः। सर्वेभ्यः मिष्टान्नानि कथं भोज्यन्ते? किं निर्वाचनं पूर्वमेव आगतं? निर्वाचनम् आगतं वा? ओह नहीं,
वस्तुतः अस्माकं दलम् अधुना राष्ट्रीयस्तरस्य राजनैतिकदलस्य स्थितिः प्राप्ता अस्ति। निर्वाचनायोगेन इति कारणात् मिष्टान्नानि वितरन्ति। का प्राप्ता? भ्रातः अस्यार्थः कः? का स्थितिः? शम्भो तिष्ठतु अधुना भ्रातरः शृण्वन्तु विषयः कश्चित् एतादृशः अस्ति। अस्माकं दलं गत विधानसभा निर्वाचने 2 आसनौ जित्वा राज्ये प्रदत्तस्य सर्ववैधमतस्य 6% मतम् अपि सुरक्षितवान्। एवं वा? तदनन्तरं राज्यस्तरीय पक्षस्य स्थितिः प्राप्ता। ततः लोकसभा निर्वाचने वयं 4 राज्येषु निर्वाचने भागं गृहीत्वा 4 आसनानि प्राप्तवन्तः। अस्तु। तथा च राज्ये प्रदत्तानां सर्वासां वैधमतानां 6% मतं प्राप्तवन्तः। एतासां सर्वासाम् उपलब्धीनाम् अनन्तरम् इदानीं वयम् आयोगे आवेदनं कृत्वा राष्ट्रीयदलस्य स्थितिं प्राप्तवन्तः। नियमानां पक्षग्रहणां च पूरणात् अनन्तरम् अस्माकं दलं राष्ट्रीयस्तरस्य प्रामाणिकतां प्राप्नोति। अहो शोभनम्। पश्यन्तु भ्रातः, एतं विषयं केनचित् अधिकेन विस्तारेण वदामि भवन्तं यत् अस्माकं कृते एतत् पदं निर्वाचनस्य प्रतीकं च आरक्षणम् आवण्टनं च आदेशः 68-उत्तर-90 वर्षानुसारेण प्राप्तम्, अथवा द इलेक्शन सिम्बल्स रिजर्वेशन एंड अलॉटमेंट ऑर्डर 1968 इत्यस्य अनुच्छेदः 60A तथा च 60B अनुसारेण प्राप्तम्। प्रेम भ्राता, समीपस्थे ग्रामे यत् अन्यदलमस्ति तत् अस्माकं दलस्य निर्वाचन चिह्ने ध्वजान् मुद्रयति। निर्वाचन प्रचारार्थं च स्वात्मानः अपि प्रस्तौति। प्रेम भ्रातः, तस्य दलस्य एतावत् साहसम्। तिष्ठतु वयं गत्वा पश्यामः। शम्भो भ्रातः, चेतनापूर्वकं कार्यं करोतु, न तु उत्साहेन। कुत्रापि गमनस्य आवश्यकता नास्ति, यतोहि भारतस्य निर्वाचन आयोगः एतासां सर्वासां समस्यानां समाधानं करोति। अहो, परन्तु भ्राता, यत् कार्यं दूरभाषेण भवितुम् अर्हति तस्य कृते भवान् शक्तेः अपव्ययः किमर्थं करोति? अधुना अस्माभिः अस्य दलस्य विरुद्धे निर्वाचनायोगे अभियोगः कर्तव्यः। तदनन्तरम् एतेषां जनानाम् उपरि निर्वाचनायोगः स्वतः एव व्यवस्थां नेष्यति। इत्युक्ते वयं न गच्छामः? न हे भ्रातः, गमनस्य आवश्यकता नास्ति। वक्तव्यम् एवम् अस्ति यत् शम्भुभ्राता भारतस्य निर्वाचन आयोगः राष्ट्रीयस्तरस्य तथा च राज्यस्तरीयस्य राजनैतिकदलानां विवादानां विलयविभागानां च निराकरणं करोति। केवलम् एतावत् कर्तव्यमस्ति। तेषां www.eci.gov.in इति जालपुटं गत्वा अभियोगं करोतु। अस्तु महोदय। प्रेम भ्रातः, तर्हि त्वं शीघ्रमेव एतत् कार्यं कुरु। चलो हो जाओ तैयार, चुनो अच्छी सरकार। एकं वचनम् अस्ति, यतः भवन्तः दलस्य कार्यकर्तारः सन्तः अपि मतदातारः अपि सन्ति, ततः भवन्तः स्वेषु दूरवाण्यन्त्रेषु सी-विजिल इति अनुप्रयोगम् अवश्यं सन्धारयन्तु। एवं यत्र यत्र किमपि दलम् अथवा समूहः अथवा व्यक्तिः अस्याः आदर्श आचारसंहितायाः विरुद्धाचरणं करिष्यति, भवन्तः तस्य चित्रं, श्रव्यं, दृश्यं वा सी-विजिल इत्यत्र स्थापनं कुर्वन्तु। अस्तु। तत्र केवलं सुनिश्चितं कुर्वन्तु यत् अभियोगं समीचीनम् अस्ति। भो प्रेम भ्रातः, एकनिमेषम्। अयं सी-विजिल इति अनुप्रयोगः किमस्ति? भो शम्भो, अस्य अनुप्रयोगेण भवान् निर्वाचनायोगस्य नेत्रं कर्णं च भवितुम् अर्हति। एवं वा? पश्यतु, यदि भवान् मतदानकक्षे अथवा अन्यत्र कुत्रापि एवं किमपि क्रियाकलापं पश्यति यत् आचारसंहितायाः उल्लङ्घनं करोति, अथवा अभ्यर्थिना तस्य कार्यकर्तृभिः वा कथमपि भवते प्रलोभनं प्रददाति, एवं अथवा भयस्य वातावरणं प्रददाति, अस्तु, तदा भवान् तत्क्षणमेव आयोगं सूचयितुं शक्नोति। अस्तु। अस्मिन् अनुप्रयोगे सूचनाप्रदानात् 100 निमेषेषु एवं व्यवस्थां ग्रहीष्यति। अहो, उत्तमं भ्रातः, भवता एतत् महत् कार्यं कृतम्। अतः अयि भ्राता, अधुना एव एतम् अनुप्रयोगं यथाशीघ्रं दूरवाण्यां स्थापयन्तु। अरे भो आदित्य भ्रातः, एकं निमेषम्, इतोपि किञ्चित् वदतु। आम्, वदतु। अस्माकं देशे प्रथमं निर्वाचनं कदा अभवत्? तथा च तदापि एतानि राजनैतिकदलानि आसन् किम्? आम्, कथयतु भ्राता। शम्भु भ्रातः, अस्माकं देशे प्रथमं
1950-910 वर्षे मतदानं जातं। तदापि राजनैतिकदलानि आसन्। तेषां कृते जनप्रतिनिधित्वं 1950-910 इति अधिनियमेन निर्मितं, यत्र 89-910 वर्षे धारा 29 योजिता। अनेन धारानुसारेण भारतस्य निर्वाचन आयोगः राजनैतिकदलानां पञ्जीकरणं करोति। अतः यदा राजनैतिकदलस्य निर्माणं भवति तदा निर्वाचन आयोगस्य निर्धारितस्वरूपे 30 दिवसाभ्यन्तरे पञ्जीकरणार्थम् आवेदनं करणीयम्। अवगतं भ्रातः, अवगतम्। आं भ्रातः, एतद् वचनमपि मनसि धारणं कर्तव्यम्। कदाचित् एतादृशमपि भवति यत् निर्वाचनेषु कस्यचित् दलस्य दुर्बलप्रदर्शनस्य कारणात् अर्थात् न्यूनं मतं प्राप्तेः कारणात् तस्य राष्ट्रियस्तरस्य तथा च राज्यस्तरस्य स्थितिः अपि निर्वाचनायोगेन निर्वृत्ता कर्तुं शक्यते। किञ्चित् पूर्वमेव एवम् अभवत्। एवं वा? आम्, तथा च एतद् बहुवारं घटितम्। अपरपक्षे एकं राजनैतिकदलं यत् राज्यस्तरात् स्वयात्राम् आरब्धवान्, पुनः अन्येषु राज्येषु निरन्तरं स्वप्रत्याशिनां कृते विजयं लब्ध्वा निर्वाचनायोगस्य दिशानिर्देशं च पूरयति। अतः तद्दलम् अद्य राष्ट्रियस्तरस्य दलं भवति। अहो, अत्युत्तमम्। तथा च किं भवन्तः सर्वे जानन्ति यत् प्रत्येकस्य राजनैतिकदलस्य स्वकीयं संविधानं भवति? भ्राता, देशस्य संविधानविषये वदति वा? न, प्रत्येकं राजनैतिकदलस्य स्वकीयं पृथक् संविधानमपि भवति, यस्मिन् देशस्य संविधानानुसारं प्रत्येकं राजनैतिकदलेन केचन नियमाः निर्मीयन्ते, यत् संविधानम् इति कथ्यते। तथा च दलस्य संविधानं भारतस्य निर्वाचन आयोगं प्रेषितुं भवेत्। केवलम् एतत् एव न, दलेन आयोगाय स्वस्य आन्तरिकनिर्वाचनानां विषये अपि सूचयितव्यम् अस्ति। आन्तरिकनिर्वाचनं किमस्ति भ्राता? आन्तरिकनिर्वाचनम् इत्युक्ते अध्यक्ष, कोषाध्यक्ष, सचिव, महासचिवानां तथा च विविधानां पदानां कृते यत् निर्वाचनं भवति तदेव। अहो, साधु भ्रातः, साधु। अद्य मया सम्भाषणद्वारा बहुविध सूचना प्राप्ता। अद्य अतीव सफलं दिवसम् अस्ति। किं भ्रातः? आगच्छन्तु भ्रातरः, कार्यं कुर्वन्तु। वाह भ्रातः, एतदेव वयं वदामः यत् राजनैतिकदलानि स्वकीयं दायित्वं ज्ञात्वा अवगम्य सर्वान् नियमान् अनुसृत्य च निर्वाचनप्रक्रियायां संलग्नाः भवेयुः। अरे, इतोपि शृणोतु, भवतः लोकप्रियः कलाकारः मनोज वाजपेयी अपि भवन्तं किमपि बोधयति। ये चुनाव का समय आ चुका है और आज जैसा कि आप जानते हैं कि प्रजातंत्र तभी कायम रह सकता है जब तक आप पूरे तरीके से अपने वोटिंग के अधिकार का पालन कर रहे हैं और उसको सेलिब्रेट कर रहे हैं। चुनाव हमारे लिए एक पर्व है प्रजातंत्र का और इसका पूरे तरीके से इस्तेमाल कीजिए। जो लोग अभी 18 साल के हुए हैं, आपको ये समझना चाहिए कि आपको सबसे बड़ा अधिकार जो अभी मिल रहा है वो है चुनाव का अधिकार। आप कैसा लीडर चाहते हैं, कैसा अपना भविष्य चाहते हैं और किस तरह का भविष्य अपने बच्चों को देना चाहते हैं, ये सब ये चुनाव और आपका वोट तय करेगा। मित्राणि, अधुना समयः अद्यतनप्रश्नस्य। आगामी सोमवासरपर्यन्तं भवन्तः स्वीयोत्तरम् अस्मभ्यम् अवश्यं प्रेषयन्तु। अपि च भवतां नाम, पत्रसङ्केतं, दूरभाषसङ्ख्यां च लिखितरूपेण प्रेषयन्तु, येन भवतां प्रमाणपत्रं, पुरस्कारं च भवतां दत्तपत्रसङ्केते प्रेषयितुं शक्यते। भवन्तः अस्माकं वाट्सएप् सङ्ख्या 9999031950 इत्यत्र उत्तराणि प्रेषयितुं शक्नुवन्ति। अद्यतनप्रश्नः अस्ति, राजनैतिकदलानां पञ्जीकरणसम्बद्धानि दिङ्निर्देशानि भारतीयनिर्वाचनायोगस्य कस्मात् जालपुटात् प्राप्तुं शक्यन्ते? पूर्वतनाङ्कस्य विजेता अस्ति झारखण्डराज्यस्य झुमरी तलैया इति क्षेत्रात् गौरवकुमारः। तथा च सम्यक् उत्तरमस्ति KYC ऐप् इति तन्त्रांशः। महोदय, भवते भूरिशः अभिनन्दनानि। मित्राणि, अधुना एतदङ्कं समापयामः। आगामी शुक्रवासरे अस्मिन्नेव समये पुनर्मिलामः।
सर्वेभ्यः नमस्कारः। मतदाता जंक्शन #मतदाता जंक्शन मतदाता जंक्शन।